संवर्णः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मा भवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शेक्षाम्याज्ञास्यामः वर्णस्वरः मात्रावरम् सामसन्तानः इत्युत्तत्सीक्षाध्यायः सह नो यशः सह नो ब्रह्मवर्चसम् अदादस्संहितायामुपनिषदं व्याख्यास्यामः पञ्चस्पतिकरणेषु अधिलोकमधिज्यौतिषमधिनित्यमधिप्रजमध्यात्मम् तानासंहिता इत्याचक्षते अथादिलोकम् पृथिवीपूर्वरूपम् ज्योतिरूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथादिज्योतिषम् अग्निपूर्वरूपम् आदित्यमुत्तररूपम् आवसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथादिविद्यम् आनाद्यपूर्वरूपम् अन्देवास्युत्तररूपम् विद्यासन्धिः प्रवचनम् सन्धानम् इत्यधिविद्यम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननम् सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अथराहनुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इतीमामहासंहिताः यगेवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्त्येन दोषेण यच्छन्दसाङ्गयो विश्वरूपः छन्दोभ्यो जमदात् सम्भवोव समेघो मेघया शृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचलचनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूतिविश्रुवम् ब्रह्मणः कोशोऽपि मेधया विहितः श्रुतं मे गोपाय आवरन्तीवितन्वाना उर्वाणादीनमात्मनः वातायन्तिमभरामस्य अन्नपाने च सर्वदा ततो मे श्रियमावः गोमतां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा इमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा यजोगमेधात् स्वाहा एषाहं स्वाहा तस्मिन् सहस्रबाहे निवगानन्तजिमते स्वाहा यथा प्रवतायन्ति तथा स्वाहावत्सरम् एवं मां ब्रह्मचारिणः आदरायन्तु सर्वतः स्वाहा पतिमेतो दीप्तमावागिप्तमावद्यस्वा भूर्भुवस्सु हरिशिवा तथा चित्तोऽन्याहृदयः आगामहस्मैतां च सुप्तीम् मावासमस्य प्रवेदयते महमिति तद्ब्रह्म स आत्मा भूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् सुव इत्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते रोरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतीनं विमहीयन्ते भुव इति सामानि सुवरिति यजुर्युंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते वैरिति वै प्राणः भुव इत्यपानः सुवरिति ज्ञानः मह इत्यन्नम् अन्नेन वाव सर्वे स्थानामहीयन्ते तावान् ततस्तच्च तत्सोऽज्ञागतयः पायो वेद स
सवेद ब्रह्मा सर्वेऽस्मै देवावनिमाहरन्ति सजनीतो उत्तरगतज आकाशः तस्मिन्मयं तस्मिन्नयं मरुतो मधोमयः अमृतो हिरण्मयः अन्तरेण तालुके गणेशस्तनहि पावनं पदे सेन्द्रज्योतिः यत्रासोऽखि शान्तो विवर्तते यमोच्यतीर्थकपाले भूरित्यग्नो प्रतिष्ठति भुव इति वायो सुवैद्यादित्यः मम इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसपदिम् वाक्पदिः चक्षुष्पदिः श्रोत्रपदिर्विज्ञानपदिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणानामं मनमानन्दं शान्तिसमर्थमवताम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं ज्योतिषोऽन्तरिक्षाः अग्निर्भोजनादित्यश्चन्द्रमा नक्षत्राणि आवमोदयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो ज्ञानोपानबुधानः समानः चक्षुष्रोक्तं मनोवात्मक चर्मभागं सज्जस्नावाक्तिमज्जा एतदधिविधाय रचिनमोदत पाण्डवं सर्वं पाण्डेनैव पाण्डवर्गस्पृणोतीति ओमिति ब्रह्मा ओमितीतकं सर्वम् ओमित्येतन्नगतिनं समाप्योपामहेत्यान्नामयन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि सगन्धन्ति ओमित्यध्वर्योपदिगणं परिगणाति ओमिति ब्रह्मा वदोति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणत्वमच्चन्नागं ब्रह्मोपात्तमानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्यायप्रवचने च सत्यं च स्वाध्यायप्रवचने च तमश्च स्वाध्यायप्रवचने च तमश्च स्वाध्यायप्रवचने च शमश्च स्वाध्यायप्रवचने च अर्थयश्च स्वाध्यायप्रवचने च अग्निहोत्रं च स्वाध्यायप्रवचने च अग्निदयश्च स्वाध्यायप्रवचने च मानुषं च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च प्रजनश्च स्वाध्यायप्रवचने च प्रजाशिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवताराधीतरः तप इति तपो नित्यपो दिष्टिः स्वाध्यायप्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः अलं वृक्षश्चरेरिवाः एति प्रत्यङ्गिरेरिवाः ऊर्ध्वमित्तो वाजिनीवत्तमदमस्मीत्तविभ्रन्तवच्चतं सुमेधा अवतोर्चितः इति त्रिजङ्गो वेदानुवचनम् वेदमनोच्चाचार्योऽन्ते वाजिनमनुशासि सत्यं वद धर्मं चर स्वाध्यायामात्मपदः आचार्याय प्रियं धनमागत्य प्रजातन्त्रं मार्गमच्छेति सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भोग्येन प्रमदितव्यं स्वाध्यायप्रवचनाभ्यान्न प्रमदितव्यं देवपितकार्याभ्यां प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि जीवितव्यानि नोदितराणि यान्यस्माकं सुचरितानि तानि तयोपाद्यानि नोदितराणि एकेदासस्येजागं सो ब्राह्मणाः तेषां प्रजातनेन प्रश्वसितव्यं सत्तयादेयम् असत्तयादेयम् प्रियादेयम् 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 संविदादेयम् अथ जनिते तत्त्वविचिकित्सा वामुक्तविचिकित्सा पाठ्यात् एतत्त ब्राह्मणाः संवर्गिणः युक्ता आयुक्ताः अदोषा धर्मकामास्युः यथा ते तत्र वन्देवन् तत्र वर्तेताः अथाभ्या आख्यातेषु ये तत्र ब्राह्मणाः संवर्गिणः युक्ता आयुक्ताः अदोषा धर्मकामास्युः यथा ते तेषु वत्सेरन् तथा तेषु वस्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदपाद्यम्
ॐ तन्नो मित्रः वरुणः तन्नो भवत्वरिजमा तन्नो बृहस्पतिः तन्नो विष्णुरुक्रमका नमो ब्रह्मणे नमस्तेवायो त्वमेव प्रत्यक्षं ब्रह्मादि त्वमेव प्रत्यक्षं ब्रह्मवादिशं प्रथमवादिशं सत्यमवादिशं तन्मामामेत् तद्वत्तारमामेत् आवीत् मत्वत्तारम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ अत्युत्तीवित्तोदिव्यतहत्तनामस्तोत्रमहामन्त्रस्य वेदज्ञातो भगवान् द्वितीयरत्नवच्छन्दः श्रीमन्महाविष्णुदेवता श्री राघवेन्द्रतीर्थगुरुतावभौमान्तर्गत भारतीरमणमुख्यप्राणान्तर्गतं सीतापरिष्टि रामचन्द्रात्मकलक्ष्मीनारायण अनुगगरित्यर्थेजपेव निरोगः ॐ नमो भगवते वासुदेवाय ॐ विट्पाय नमः ॐ विट्पं विट्सवभजट्टारो भूतभव्यभवत्प्रभः भूतगद्भूतगद्भावो भूतात्मः भूतभावनः भूतात्मा च मुक्तानान्तरमागतिः अमेयपुरुषस्साक्षी योगो योगविदानीतात्मा पुरुषेश्वरः सर्वस्य वस्तानभूतादिर्निधिरं जयः सम्पनो भावनो भक्ता स्वयंभो शम्भरादित्या पुष्कराक्षो महात्मनः अनादिनिधनो धाता विदाता अप्रमेयो विशेषे च पद्मनाभो मनःपरः विश्वकर्मानस्तश्च सरिष्ठस्तुरोधः अग्राय शाश्वतकृष्णो रोहिताक्षप्रदत्तना प्रभुवत्तिरमुद्धाम पवित्रं मङ्गलं पदम् ईशानप्राणप्राणवतीश्वश्रेष्ठप्राप्ति हिरण्यगर्भो भूगर्भो माधवो मधुसूदना ईश्वरो विक्रमे तन्मे मेधावी विक्रमक्रम अनन्तरो राजशक्तिकृतात्मा तेजो शरणं धर्म विश्वेदाभाव आसंवत्सरो व्यायसत्यसवदर्शना अजः सर्वेश्वरस्य सिद्धिसर्वादिष्टा ईशानपिरमेयात्मा सर्वयोगविनिष्ठः वसुवसुना सत्यसमात्मा समितस्मा अमोघपुण्डरीकाक्षो विष्णुमाचाकृति रुद्रो बहुशिराव पुरविश्वशोनीचित्तमा ममदर्शनास्वस्तानो बलारो महातवाः सर्वगस्सर्वविद्वान् वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्तरिः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षः चतुरात्माचतुर्युगश्चतुर्धं चतुर्विनः विष्णु भोजनं भोक्ता सहिष्णुयोगः अनघो विजयो तेजा विषयो निपुनर्वसः उपेन्द्रो वामनप्रां समोघ दीन्द्रसङ्गगस्तर्वोत्तात्मा नियमो नमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः महासारो महाबलः महाबुद्धिः महावीर्यो महाशक्तिः महाद्विः अनिर्देशो पुष्टिमानमे आत्मा महादुर्ग महेश्वासो महीपद्मा श्रीनिवाससदानन्दी अनिरुद्धः सदानन्दो गोविन्दो गोविनां पदिगे वैशिष्टमनोहंसो सुवर्णो भृगोत्तमा जोदन्वन्तनन्दाष्टा विजनहत्तासुरादिवा गुरुन्दमोहामा सत्यस्तस्यपराक्रमः वादस्पतिर्वादी अगणीकामणी श्रीमा ज्ञानो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षरसहस्रवा आवर्तनो निभक्तात्मा सम्बुद्धः आसमस्ततो बुद्धिनिरोधरणीयः नैकरूपो बृहद्रूपः श्रीविष्टप्रधानः ओजस्तेजो त्रिपुरप्रकाशनामुदात्मनः रुद्रस्पष्टाक्षरो मन्तस्कन्धां शोभासुरविहितिके अमृतां शोभामानसुजमित्रेश्वरः औषधं जगत्सेजोधर्मरात्मः भूतभव्यवर्णाधर्मणकामनोरः उदादिगतिरोवत्तो नेकमायो महाशनः अदृशो व्यक्तरूपस्सहस्रनिधनस्तजः विश्वो विशिष्टशिष्टैकरणेन पुरोपजः क्रोधः क्रोधगत्कर्ता विश्वबाहुमेधरः अजरप्रजलप्राणो वासवाञ्जः अपामिदिनशिवानां कप्रप्रतिष्ठा स्कन्दस्कन्दो निरोधरतो वायुवाहनः वासुदेवो
बृहद्भानो राजदेव पुरन्दरः अशोकसारणसारशूरशूरश्रेष्ठः अनुकूलसावत्रपत्नी पत्नीशः पद्मनाभोर्विन्दाक्षपद्मवतुश्रीरुद्र नातिरुद्रोर्दात्मा महाक्षोकरपुत्रः अतुरश्वर्गो भीमसंयोगहरिरति सर्वलक्षणलक्षण्यो लक्ष्मीनाथमिदिञ्जयः विदीक्षतो हितो नागो हेतुदामोदरः मणिधरो महाभागो योगाञ्चासः उद्धवश्रोतमन्देव श्रीकल्पपरमेश्वरः तरणकारणं सर्वाधिकारः व्यवसायो व्यवस्थानसंस्थानसाधोद्भवः परमिति परमस्तत्त्वश्रेष्ठः रामो विरामो विरलो मार्गो नियोन्योन्यः वीरशक्तिमहाश्रेष्ठो धर्मोधर्मोत्तमः वैकुण्ठपुरुषप्राणप्राणो हिरण्यगर्भशत्रुन्यो व्याप्तो वायुरोक्षदः ऋतुसुतशृङ्गालः परमेश्वरीपरितः उग्रसंवत्सरो दक्षो विश्रामो विश्वलक्षः निस्सारस्तारस्तानं प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभूमो महानः हरिर्विघ्नस्तविष्टो गोधर्मयुगो महाबलः नक्षत्रेण शक्ति सर्वलक्ष्मीमुक्तात्मा सर्वज्ञानमुत्तमं सूक्ष्म मनोहरो जगत्प्रोदो वीरबाहुर्विदानः स्वापनसुरसोयापि नेकात्मानैककरुमुक्त वत्सलो वत्सलो वत्सेनकरभुवनेश्वरः धर्मबुद्धर्मबुद्धर्मे सत्संवत्सरम् अविद्याता सहस्रांशु विधाता कृतलक्ष्मणः नमस्ते निस्सत्स्य शिवो भूमहेश्वरः आदिदेवो महादेवो देवेशो देवपितृः उत्तरलोको देवोक्ता ज्ञानगम्यमुराधनः शरीरमो जगद्भोक्ता कलिन्दो भूरिदक्षिणः सोमो रथस्वमः विनयोजस्य पतिः जीवो विनीनाथाक्षी मुकुन्दो विदविक्रमः अम्बोरिदन्नथाम्बोधिजोक्तगः अजो महारथाहोर्योदितामित्रप्रमोदनः आस्तिकविराजार्या कदज्ञो वेदिनीपदिः विपदस्य धनादिक्तो महाकुशक्तदान्तगद महामराहो गोविन्दास्ते शङ्करनागरे भूयो रमेयो रमणः वीराजसाम्बो कृष्णो कृष्णमोदः वैनो वारणो विक्षपुष्टराक्षमानः भगवान् भगवानीनायकः आदित्यो ज्योतिरादित्य सहिष्णुतरः ब्रह्माण्डकवर्षधारणो जगतः श्रीवत्सवच्चा श्रीवास श्रीपति शिवकामः श्रीविवाहः श्रीधर श्रीकरश्रेय श्रीमाधवप्रेषयः स्वच्छस्वन्दसदानन्दो नन्दितोतिगणेश्वरः दिव्यात्मा दिव्यात्मा सच्चित्तिचिन्मयः देवी नन्दसदस्सुरणेशसहस्रः भूषयो भूषणो देवशोभशोभराणः अतिष्मारचितमो चितात्माशोभनः अनिरुद्धो प्रतिरक्षणः काले निमावेन शौर्यशूरजनेश्वरः कामदेव कामपाल कामी कामितरामः अनिर्देशवतो विष्णु वीरो नन्दो नन्दया ब्रह्मज्ञो ब्राह्मणज्ञ महाकरो महाकर्मा महातेजो महोदरः महाकृतुर्महायज्ञो महायज्ञो महाकवि सव्यस्तव प्रियस्तोत्रं सुधिसोहारं प्रियः पूर्णपूर्णेदा पुण्य पुण्यतीर्थरामयः मनोजपश्रीनगरो वसुदेवो वसुप्रः वसुप्रयो वासुदेवो वसुवसुमानवी सत्तरि सत्तरि सत्ता सद्भुति सर्वरायः श्रेष्ठ सन्निवास श्रियामः रूधावासो वासुदेव सर्वासुरयोधनः दरभारतभवतोऽन्तर्वापरः विश्वमूर्तिर्महामूर्तिर्वित्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिसदात्मनः एकोनेकसर्वकिमेकपदमुत्तमम् लोकबन्धो लोकनाथो पादयोगत्वत्सरः स्वर्णवर्णो हेमाङ्गो वराङ्गस्य
वीरः विषमशून्यो शीलशरः अमानिमादवमानियो लोकस्वामी त्रिलोकः सुमेधावी धन्यां सवेदाकारः तेजो विशोधितः सर्वसत्त्वामरः अयप्रभवि करोगणैकशुद्धोगणादिभ्यः चतुर्मूर्तितर्वाणो चतुर्व्यूहश्चतुर्विधिः चतुरात्मा चतुर्भावः चतुर्वेदैकपात् समागतो निरतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गोदरावासोदरारिः इंद्रकर्मा त्रिकर्मा त्रिभागमः उद्भवसुन्दरसिन्दूरस्मनावस्तिलोचनः अर्को वाससनश्रीवी जयन्तः सर्वविजयी स्वमरिन्दुरशोभसर्वभागीश्वरेश्वरः आर्यो भागवतो महाभूतानि कुमरकुमरकुन्दभजनमानोनिलः अमृतासो सुरभुसुरभजनसरोमुखः सुरभजनसत्तापनः नगरो नोरुम्बरवस्तत्समुखः साची सत्यजीवसत्यैलासवाः मोदिनजोचित्यो त्रैनाशनः अनुर्भक्तस्तूलो नवनिर्मोहः मधुतस्तदस्वास्य वंशोधनः भारतप्रभुः आश्रमसमनशिक्षाणापरोवायुवानां धर्मधर्मधर्मेवाधिवादमयानः अपरायस्य वसोन्यन्तानेवनः तत्त्ववांसातिदस्य सत्यधर्मप्रायणः अभिप्राय प्रियावो न प्रियतर्प्रीतिवर्णः विहायसरतिर्ज्योतिसुरसुन्दरविभो रविविलोचन सूर्यसवितारविलोचनः अनन्तो भोक्तास्तुभोक्ताः अनिर्विघ्नसदाकाशीलो भातिष्ठान्मुक्तः स्वस्तिदस्वस्तिदस्वस्तिदस्वस्तिदक्षिणः अवकुलकुलविचक्रीविक्रमीरुदिशासनः शब्दान्वशब्दसहस्रश्रीशरः काकुलदक्षिणान्यः विद्वत्तमो विद्वयो पुण्यश्रवणनिर्मः उत्तारणो विद्यारणो जीवनप्रयोजनः अनन्तरूपो अनन्तश्री जीवन्योपयामः तद्रशोत्रीरात्मा विदिशो व्यादिशो दिशः अनादिपूर्वो लक्ष्मी सुजो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणिलयो दाता पुष्पः सप्रजाकरः प्राणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भूतवस्तुवस्ताः प्रविदामः यज्ञो यज्ञवदिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञप्रत्यज्ञकृत्यज्ञी यज्ञभुव्यज्ञसाधनः यज्ञाङ्गदुर्यज्ञपुण्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैज्ञानः सामगायनः देवकी नन्दनी स्रष्टा श्री सम्पापनाशनः शङ्खवृन्नन्दकी चक्री शारदगदाधरः रदाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम नमोत्पन्नाय सहस्रमूर्तये सहस्रपादाशीशोर्वाभवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ॐ नमः इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो ध्रुवाणि धर्मधर्मः श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः प्रयुपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आत्मा विषण्णा
नित्यनारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यस्य सकलं परस्मै नारायणायति समर्पयामि संकर्षणो निरुद्धस्य शेषां देवदेवतां सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो लोपदेकर्ता केशवो गरुडध्वजः श्रीमानारायणसंसदः श्रीपुण्डरीकाचा सर्वदेवस्ततो हरिः येन सिंहो महासिंहा पुत्राकारपुरातनः महानाथो महीपत्ता पुरुषोत्तमः चोलभक्तप्रियेच्चान्तो ब्रह्मादीनावनपदः श्रीनिधित्तर्वभूतानां भयनाशनः श्रीरामो रामभद्रश्च श्रीरामो राम वदस्य ओ वन्दे